मित्राणि नमः संस्कृताय सम्प्रति वार्ताः श्रूयन्ताम्। हस्तक्षेपो मास्तु अमेरिका ये जागरा नवदेहली अरविंद केजरीवालस्य बन्धनं कांग्रेस खातान्वेषणं च प्रति आक्षेपम् अमेरिका व्यक्त्यकरोत्। एतद्विषये भारतं परोक्षरूपेण जागरां दत्त्वा अस्माकं आन्तरिकविचारेषु विदेशीयानां हस्तक्षेपो नावश्यकः इति पुनः उच्चारयत्। विदेशांग विभागस्य वक्ता रणधीर जायसवाल वार्तागोष्ठ्यां भाषमाणः भारतं स्वतन्त्रं राष्ट्रमिति वक्तुम् अभिमानोऽस्ति अस्मासु। अस्माकं देशस्य निर्वाचने न्यायविचारे च विदेशी शक्तीनां हस्तक्षेपो नोचितः। अस्माकं प्रजाप्रभुत्वं विदेशी आक्रमणात् रक्षितुं समर्थम् अस्ति इति अवदत्। अग्रे सरामः। सीमरक्षणे नास्ति सन्धानं नवदेहली सीमविचारे चीनां विरुध्य तीव्राक्षेपं कृतवान् विदेशांग सचिव एस जयशंकरः लिखितसन्धानं पालयितुं चीनादेशः विफलो सञ्जातः इति आरोपम् अकरोत्। मलेशिया प्रवासे विद्यमानः सः तत्र माध्यमस्य प्रश्नम् उत्तरन् सीमरक्षणं सर्वकारस्य प्रथमा आद्यता इति अवदत्। भारत चीनयोः मध्ये सम्बन्धः संकीर्णो वर्तते। 20विंशत्योत्तर-20सहस्रतमे वर्षे चीन देशः सीमासन्धानम् उल्लङ्घयत्। एतेन सीमप्रदेशे उद्विग्नता रक्तपातः च समजायत। एतद्विषये चीनादेशः स्पष्टकथनं नादात्। सीमरक्षण संबंधे किमपि सन्धानं न क्रियते। चीनादेशेन सह अग्रिमदिनेषु अस्माकं सम्बन्धः कथं भवति इति आधारेण सीम्नि सेनानियोजनस्य निर्धारणं भविष्यति इति उदतरत्। 70-30 योजना रहस्य नवदेहली इदानीन्तने लोकसभा निर्वाचने 70-30 स्थानानि जेतुं भाजपक्षः मिशन 70-30 लक्ष्यम् अस्थापयत्। मिशन 70-30 लक्ष्यम् अस्थापयत्। एतद् असाध्यम् इति प्रतिपक्षाणां कथनम् अस्ति चेत् साकारीकर्तुं भारतीय जनता पक्षः वर्षद्वयतः तन्त्रं कृतवान् इति रहस्यं प्रकाशं गतम्। 19-द्विसहस्रतमे वर्षे जितस्थानानाम् अपेक्षया अधिकस्थानानि जेतव्यानि एव इति 20-द्विसहस्रतमे वर्षे कार्यतन्त्रं न्यरूपयत्। 19-द्विसहस्रतम वर्षस्य लोकसभा निर्वाचने पराजितानां स्पर्धाम् एव आकृतानां 44-100 प्रदेशानां पट्टिका कृता। ततः सा पट्टिका 60-100 पर्यन्तं वर्धिता। मिशन 70-30 साकारीकरणाय एतानि क्षेत्राण्येव भारतीय जनता पक्षाय मूलाधाराणि इति ज्ञायते। एतेषु सभा शोभायात्रा इत्यादीनाम् आयोजनेन 60-100 क्षेत्र मध्ये अर्धं वा स्थानानि प्राप्तव्यानि इति ध्येयं वर्तते। 19-द्विसहस्रतमस्य वर्षस्य क्षेत्राणि अपि रक्षित्वा नूतनतया 80 क्षेत्रेषु जय प्राप्ते मिशन 70-30 इति लक्ष्यं साध्यते। श्रोतारः अग्रे सरामः। मुख्यमंत्री गुरुन् अवन्दत। मैसूरु कर्नाटक राज्यस्य मुख्यमंत्री सिद्धरामय्य मंगलवारस्य प्रातः अभिनव शंकरालयम् आगत्य जगद्गुरून् श्री विधुशेखर भारती स्वामी वर्यान् नमस्कृत्य आशीर्वादान् प्राप्नोत्। तेन सह तत्पुत्र डॉक्टर यतीन्द्रः लोकसभा स्थानाभ्यर्थी श्री एन लक्ष्मण
श्री एच.वी. राजीवः अन्ये प्रमुखाश्च श्रीचरणानुग्रहं प्राप्नुवन्। PhD प्रवेशाय NET अलम नवदेहली PhD पदवी प्रवेशाय 24 तथा 25 द्विसहस्र वर्षारभ्य राष्ट्रियार्हता परीक्षायाः अंकाः पर्याप्ताः इति विश्वविद्यालये धन सहाय आयोगः UGC असूचयत्। PhD प्रवेशाय विश्वविद्यालयाः उन्नत शिक्षण संस्था च प्रत्येकं प्रवेश परीक्षां न कुर्युः। जून डिसेम्बर मासयोः प्राचल्यमानायां नीट परीक्षायां प्राप्ताङ्काः शोधछात्रेभ्यः पर्याप्ताः। एतेन क्रमेण छात्रेभ्यः अपरशिक्षायाः सिद्धता कार्यं न वर्तते इति अधिकारी असूचयत्। एतावता पूर्वं नीट परीक्षां जूनियर रिसर्च फेलोशिप कन्यान शोध साहचर्य सहायक प्राध्यापक स्थान नियुक्ते केवलम् उपयुक्ते स्म। राज्यसभायाः 54 सदस्याः निवृत्ताः। नवदेहली पूर्व प्रधानमन्त्रिणं मनमोहन सिंह केंद्र सचिवं राजीव चंद्रशेखरं च संयोज्य 54 सदस्याः राज्यसभाया निवृत्ताः। एतेषां मध्ये केषाञ्चन अवधिः मंगलवासरे समाप्ता चेत् केचन बुधवासरे निवृत्ता अभवन्। केंद्र सचिव अश्विनी वैष्णव, धर्मेंद्र प्रधान, मनसुख मांडवीय, पुरुषोत्तम रूपाल, वी मुरलीधरन, भूपेंद्र यादव, नारायण राणे, एल मुरुगन च निवृत्त सचिवाः वर्तन्ते। एतेषां मध्ये अश्विनी वैष्णवं मुरुगन च विहाय अन्ये लोकसभा निर्वाचने अभ्यर्थिनः सन्ति। पूर्वतन केंद्र सचिव प्रकाश जावडेकर एसपी पक्षस्य, जया बच्चन आरजेडी पक्षस्य, मनोज कुमार कांग्रेस पक्षस्य, नासिर हुसैन अभिषेक सिंघवीश्च निवृत्ता। एतेषां मध्ये पुनश्च केचन राज्यसभायै सदस्यरूपेण चिताः। प्रिय श्रोतारः, अद्यतनीया वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतं। वन्दे संस्कृतमातरं, वन्दे भारतमातरं। नमो नमः।